अथर्वेदे प्रथमाष्टके षष्ठोऽध्यायः। ॐ इन्द्रो मदाय वावृधे शवसे वृत्रः नृभिः तमिन्महत्स्वाजिषूते मर्भे हवामहे सवाजेषु प्रणो विशत् असिरसेन्योऽसि भूरि परा दधिः असि दभ्रस्य चिद्वृधो यजमानाय शिक्षसि सुन्वते भूरि ते वसु यदुदीरत आजयो धृष्णवे धीयते धना युक्ष्वामदच्युता हरीकम् हनः कम्बसौ दधोऽस्मान् इन्द्रवसौ दधः कृत्वा महान् भीम आवावृधे शवाः श्रियरिष्व उपाकयोर्निशिप्रीहरिमान् दधे हस्तयोर्वज्रमायसम् आपप्रौपार्थिवम् रजो बद्बधेरोचनादिवि न त्वावाङ्गिन्द्र कश्चन न जातो न जनिष्यतेति विश्वम् ववक्षिथ यो अर्यो मर्तभोजनम् परा ददादिदाशुषे इन्द्रो अस्मभ्यम् शिक्षतु विभजा भूरि ते वसुभक्षीयत पराधसः मदे मदेहिनो ददिर्यूथा गवामृजुक्रतुः सङ्गृभाय पुरुषतो भया हस्त्या वसुशिशिराय आभरा मादयस्व सुते स चाशवसे शूरराधसे विद्नाहि त्वा पुरो वसुमुपकामान् ससृज्महेथा नोविता भव एते त इन्द्रजन्तवो विश्वम् पुष्यन्ति वार्यम् अन्तर्हिख्यो जनानामर्यो वेदो अदाशुषान्तेषान्नो वेद आभरा उपोषु शृणु हि गिरो मघवन्मा तथा इव यदा नः सूनृतावतः कर आदर्थया स इत्योजान्विन्द्रते हरीः अक्षन्नमीमदन्तः ह्यवप्रिया अधूषत अस्तोषतस्वभानवो विप्राणविष्ठया मतीयो जान्विन्द्रते हरीः सुसन्दृशन्ता वयम् मघवन्वन्दिषीमहे प्रनूनम् पूर्णवन्धुरस्तुतो याहि वशाङ्कनुयो जान्विन्द्रते हरीः सघातम् वृषणम् रथमधितिष्ठादिगोविदम् यः पात्रम् भार्यो जलम् पूर्णमिन्द्रचिकेतति यो जान्विन्द्रते हरीः युक्तस्ते अस्तु दक्षिण उत सव्यः शतक्रतो चेन जायामुपप्रियाम् मन्दानो याह्यन्धसो यो जान्विन्द्रते हरीः युनज्मिते ब्रह्मणा केशिना हरि उपप्रयाहि दधिषे गभस्त्योः उक्त्वा सुतासोरभसा अमन्दिषुः पूषण्वान्वज्रीन् समुपज्ञामदः अश्वावति प्रथमो गोषु गच्छति सुप्रावीरिन्द्रमर्त्यस्तवोतिभिः तमित्पृणक्षिवसुना भवीयसा सिन्धुमापो यथाभितो विचेतसः आपो न देवीरुपयन्ति होत्रियमवः पश्यन्ति विततं यथा रजाः प्राचैर्देवासः प्रणयन्ति देवयुम् ब्रह्म प्रियम् जोषयन्ते वरा इव अधिद्वयोरदधा उक्थ्या अम्बजो यतसृचा मिथुनायासपर्यताः असंयत्तो व्रतेते क्षेति पुष्यति भद्रा शक्तिर्यजमानाय सुन्वते आदङ्गिराः प्रथमम् दधिरेव य इद्धाग्नयः शम्यायेषु कृत्यया सर्वम् पणेः समविन्दन्त भोजनमश्वावन्तम् गोमन्तमापशुन्नराः यज्ञैरथर्वा प्रथमः पथस्तते ततः सूर्यो व्रतपावेन आजनि आगा आजदुषना काव्यः स जायमस्य जातममृतम् यजामहे बर्हिर्वायत्सपत्याय वृज्यतेऽर्को वा श्लोकमाघोषते दिवि ग्रावा यत्र वदति कारुरुक्थ्या अस्तस्येदिन्द्रो अभिपित्रेषु रण्यति
असाविसोम इन्द्रतेशविष्ठधृष्णवागहि आत्वा पृणक्त्विन्द्रियम् रजः सूर्यो न रश्मिभिः इन्द्रमिद्धरीव हतो प्रतिधृष्टशवसम् ऋषीणाम् च स्तुतिरुपयज्ञम् च मानुषाणाम् आतिष्ठवृत्रहन्रथम् युक्ता ते ब्रह्मणा हरिः अर्वाचीनम् सुते मनोग्रावा कृणोतु भग्मुना इममिन्द्रसुतम् विभज्येष्ठममर्त्यम् मदम् शुक्रस्य त्वाभ्यक्षरम् धारा ऋतस्य सादने इन्द्रायनो नमर्चतोक्थानि च ब्रवीतन सुता अमत्सुरिन्दवो ज्येष्ठम् नमस्यतासहाः न किष्त्वद्रथीतरो हरि यदिन्द्रयच्छसे न किष्ट्वानुमज्मना न किस्वश्व आनशे य एक इद्विदयते वसुमर्तायदाशुषे ईशानो अप्रतिष्कुत इन्द्रो अङ्गा कदामर्तमराधसम् पदाक्षुम्पमिव स्फुरत् कदा नः शुश्रवद्गिर इन्द्रो अङ्गा यश्चिद्धित्वा बहुभ्य आसुतावाम् आविवासति उग्रम् तत्पत्यते शव इन्द्रो अङ्गा स्वादोरित्थाभिशोभतो बद्धः पिबन्ति गौर्याः या इन्द्रेण सयावरीर्वृष्णा मदन्ति शोभसे वस्वीरनुस्वराज्यम् ता अस्य पृशनायुवः सोमम् श्रीणन्ति पृष्णयः प्रिया इन्द्रस्य धेनवो वज्रम् हिन्वन्ति सायकम् वस्वीरनुस्वराज्यम् ता अस्य नमसा सहस्र पर्यन्ति प्रचेतसः व्रतान्यस्य षष्टिरे पुरोणि पूर्वचित्तये वस्वीरनुस्वराज्यम् इन्द्रो दधीचो अस्थभिर्वृत्राण्यप्रतिष्कुतः जघाननवतीर्नव इच्छन्नश्वस्य यच्छिरः पर्वतेष्वपश्रितम् तद्विदच्छर्यणावति अत्राहघोरमन्वतनामत्पष्टुरपीच्यम् इत्था चन्द्रमसो गृहे को अद्य युङ्क्ते धुलिगाऋतस्य शिमीवतो भामिनो दुर्हृणायूर आसन्निशो हृत्स्वसोमयो भून्य एषाम् भृत्या मृणधत्सजीवात् क ईशते तुज्यते को बिभाय कोमम् सते सन्तमिन्द्रम् को अन्ति कस्तोकाय क इभायोतरायेऽधिब्रवत्तन्वे एको जनाय को अग्निमीट्टे हविषा घृतेन सृजाय जाता ऋतुभिर्ध्रुवेभिः कस्मै देवा आवहानाशु होमकोमम् सते वीतिहोत्रः सुदेवः त्वमङ्गप्रशंसिषो देवस्य विष्ठमर्त्यम् न त्वदन्यो मघवन्नस्ति मर्डितेन्द्रब्रवीमि ते वचाः मा ते राधांसि मात ऊतयो वसोऽस्मान् कदाचनादभन् विश्वाचन उपमिमीहि मारुषवसूनि चर्षणिभ्यः प्रजे शुम्भन्ते जनयो न सप्तयो यामन् रुद्रस्य सूनवः सुदंससः रोदसीहि मरुतश्चक्रिरे वृथे मदन्ति वीरा विदथेषु धृष्वयः त उक्षितासो महिमानमाशत दिवि रुद्रासो अधिचक्रिरे सदाः अर्चन्तो अर्कम् जनयन्त इन्द्रियमधिश्रियो दधिरे पृष्णिमातरः गोमातरो यच्छुभयन्ते अन्तिभिस्तनोषु शुभ्रादधिरे विरुक्मतः बाधन्ते विश्वमभिमाति नमपवर्त्मान्येषामनुरीयते हृदम् विये भ्राजन्ते सुमखासवृष्टिभिः प्रच्यापयन्तो अच्युताचिदोजसा मनोजुगो जन्मरुतो रथेष्वा वृषौ रातासः पृषतीरयुग्धम् प्रयद्रथेषु पृषतीरयुग्धम् वाजे अद्रिम् मरुतो रंहयन्तः उतारुषस्य विष्यन्ति धाराश्चर्मे बोधभिर्व्युन्दन्ति भूमा
आवो वहन्तु सप्तयो रघुष्यतो रघुवत्ता नः प्रतिगातबाहुभिः सीदता बर्हिरुरुवः सदस्कृतम् मारयध्वम् मरुतो मध्वो अन्धसः ते वर्धन्तः स्वतवसो महित्वनानाकन्तस्थुरुचक्रिरे सदाः विष्णुर्यद्धावद्वृषणम् मदच्युतम् वयो न सीदन्नधिबर्हिषि प्रिये शूरा इवेद्युयुधयो न जग्भयश्रवस्य वो न पृतनासु येतिरे भयन्ते विश्वा भुवना मरुद्भ्यो राजान इव त्वेष सन्दृशो नराः त्वष्टा यद्वज्रम् सुकृतम् हिरण्ययम् सहस्रभृष्टिम् स्वपा अवर्तयत् धत्त इन्द्रो नर्यवांसि कर्तवेहन् वृत्रम् निरपामौब्जगर्णवम् ऊर्ध्वन्नुनुद्रे वतन्त ओजसादादृहाणम् चिद्भिभिदुर्विपर्वतम् धमन्तो बाणम् मरुतः सुदानवो मदे सोमस्यरण्यानि चक्रिरे जिह्मन्नुनुद्रे वतन्तया दिशासिञ्चन्नुत्सङ्गोतमाय तृष्णजे आगच्छन्ति मम सा चित्रभानवः कामम् विप्रस्य तर्पयन्तधामभिः यावः शर्म शशमानाय सन्ति त्रिधातूनि दाशुषे यच्छताधि अस्मभ्यन्तानि मरुतो वियन्तरयिन्नो धत्तवृषणः सुवीरम् मरुतो यस्य हि क्षये पाथादिवो विमहसः स सुगोपातमो जनाः यज्ञैर्वा यज्ञवाहसो विप्रस्य वामतीनाम् मरुतः शृणुताहवम् उत वाजस्य वाजिनो नु विप्रमतक्षत सगन्ता गोमतिव्रजे अस्य वीरस्य बर्हिषि सुतः सोमोदिविष्टिषु उक्थम् मदश्च शस्यते अस्य श्रोषन्त्वा भुवो विश्वायश्चर्षणीरभि सूरञ्चित्ससृशीर्षाः पूर्वीभिर्हि ददाशिम शरद्भिर्मरुतो वयम् अवोभिश्चर्षणीनाम् सुभगः स प्रयज्यवो मरुतो अस्तु मर्त्याः यस्य प्रयांसि पर्षथ शशमानस्य वानरस्वेदस्य सत्यशवसः विदाकामस्य वेनतः योऽयम् तत्सत्यशवस आविष्कर्तमहित्वना विद्यता विद्युता रक्षाः गूहता गुह्यन्तमो वियात विश्वमत्रिणम् ज्योतिष्कर्ताय दुष्मसि प्रत्वक्षसः प्रतमसो विरप्शिनो नानता अविथुरार्जीषिणाः दुष्टतमासो नृतमासो अञ्जिभिर्व्यानज्रे केचिदुस्रा इव स्त्रुभिः उपह्वरेषु यदचिध्वञ्जयिम् वय इव मरुतः केनचित्पथा स्तोतन्ति कोशा उपवोरथेष्मा घृतमुक्षता मधुवर्णमर्चते प्रैषामज्मेषु विथुरेव रेजते भूमिर्यामेषु यद्धयुञ्जते शुभे ते क्रीडयोधुनयो भ्राजदृष्टयः स्वयम् महित्वम् पनयन्त धूतयः स हि स्वसृत्पृषदश्वो युवागणो या ईशानस्तविषीभिरावृतः असि सत्यर्णया वानेद्योऽस्याधियः प्राविताथा वृषाः गणः पितुः प्रत्नस्य जन्मना वदामसि सोमस्य जिह्वा प्रजिगाति चक्षसा यदेमिन्द्रम् शम्यक्वाण आशतादिन्नामानि यज्ञियानि दधिरे श्रियसेकम् भानुभिः सम्मिमिक्षिरे ते रश्मिभिस्तर्क्वभिः सुखादयाः ते वाशीमन्त इष्मिनो अभीरवो विद्रे प्रियस्य मारुतस्य धाम्नाः आविद्युन्मद्भिर्मरुतः स्वर्गैरथेभिर्यातवृष्टिमद्भिरश्ववर्णैः आवर्षिष्ठया न इशामयो न वप्तता सुमायाः ते ऋणेभिर्वरमापि शङ्गैः शुभे कञ्यान्तिरथतोर्भिरश्वैः रुक्मो न चित्रस्वधिदेवान् पव्यारथस्य जङ्घनन्त भूमा श्रियेकम् वो अधितनूषु वाशीर्मेधावना न कृणवन्त ऊर्ध्वा युष्मभ्यङ्कम् मरुतः सुजातास्तु विद्युम्नासो धनयन्ते अद्रिम्
अहानिवृद्धाः पर्याव आगुरिमान् धियम् वार्कार्याम् च देवीम् ब्रह्म कृण्वन्तो गोतमासो अर्कैरोर्धन्नुद्र उत्सधिम् विबध्यै एतत्यन्नयोजनमचेति सस्वर्हयन्मरुतो गोतमो वः पश्यन् हिरण्यचक्रानयो दंष्ट्रान् विधावतो वराहून् एषास्यावो मरुतो न भर्त्रे प्रतिष्ठोभति वाघतो न वाणी अस्तोभयद्वृथा सा मनुस्वधाङ्गभस्त्योः आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदविद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानाम् भद्रासु मतिरर्जूयताम् देवानाम् रातिरभिनो निवर्तताम् देवानाम् सख्यमुपसेदिमा वयम् देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहोमहे वयम् भगम् मित्रमदितिन्दक्षमस्विधम् अर्यवणम् वरुणम् सोममश्विना सरस्वती नः सुभगामयस्करत् तन्नो वातो मयो भुवातु भेषजम् तन्माता पृथिवी तत्पिताद्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतम् धिष्ण्यायुवम् तमीशानम् जगतस्तस्थुषस्पतिम् धियम् जिन्वमवसेहूमहे वयम् पूषा नो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृषदश्वा मरुतः पृश्निमातरः शुभय्यावानो विदथेषु जग्मयः अग्निजिह्वामनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रम् कर्णेभिः शृणुयाम देवा भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवांसस्तनोभिर्व्यशेम देवहितम् यदायुः शतमिन्नु शरदो अन्ति देवायत्रानश्चक्राजरसन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिषतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् ऋजुनीतिनो वरुणो मित्रो नयतु विद्वान् अर्यमा देवैः सजोषाः ते वस्वो वसवानास्ते अप्रमोरामहोभिः व्रता रक्षन्ते विश्वाः ते अस्मभ्यम् शर्मयम् सन्नमृतामर्त्येभ्यः बाधमाना अपद्विषाः विनः पथः सुविताय चियन्त्विन्द्रो मरुताः पूषा भगो वन्द्यासः उत नो धियोगो अग्राः पूषन् विष्णवे वयावः कर्ता न स्वस्तिमताः मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्तोषधीः मधुनक्तमुतोषसो मधुमत्पार्थिवम् रजाः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमान् सूर्याः माध्वीर्गावो भवन्तु नः शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः त्वम् सोमप्रचिकितो मनीषा त्वम् रजिष्ठमनुनेषि पन्थाम् तव प्रणीते पितरो न इन्दो देवेषु रत्नमभजन्त धीराः त्वम् सोमक्रतुभिः सुक्रतुर्भूस्त्वम् दक्षैः सुदक्षो विश्ववेदाः त्वम् वृषा वृषत्वेभिर्महित्वा द्युम्नेभिर्द्युम्न्यभवो नृचक्षाः राज्ञो नु ते वरुणस्य व्रतानि बृहद्गभीरम् तव सोमधाम
शुचिष्त्वमसि प्रियो न मित्रो दक्षाय्यो अर्यमेवासि सोम या ते धामानि दिवि या पृथिव्याम् या पशुपतेष्वोषधीष्वप्सु तेभिर्नो विश्वैः सुमना अहेळन् राजन् सोमप्रतिहव्यागृभाय त्वम् सोमासि सत्पतिस्त्वम् राजोतवृत्रः त्वम् भद्रो असि क्रतुः त्वम् च सोमनो वशो जीवातुन्नमरामहे प्रियस्तोत्रो वनस्पतिः त्वम् सोममहे भगन्तम् यो नर्तायते दक्षम् दधासि जीवसे त्वन्नः सोम विश्वतो रक्षा राजन्नघायतः नरिष्ये त्वावतः सखा सोमयास्ते मयो भुव ऊतयः सन्ति दाशुषे ताभिर्नो विता भव इमम् यज्ञमिदम् वचो जुजुषाण उपागहि सोमत्वन्नो वृथे भव सोमगीर्भिष्ट्वा वयम् वर्धयामो वचो विदाः सुमृळीको न आविश द्वयस्फानो अमीवहावसुवित्पुष्टिवर्धनः सुमित्रः सोमनो भव सोमरारन्धिनो हृदि गावो न यवसेष्वा मर्य इव स्व ओक्ये यः सोमसख्ये तव रारणद्देवमर्त्याः तम् दक्षः सजते कविः पुरुष्याणो अभिशस्ते सोमनिपाह्यम् हसः सखा आसुषेव एधिनः आप्यायस्व समेतु ते विश्वतः सोमवृष्ट्यम् भवावाजस्य सङ्गथे आप्यायस्वमदिन्तमसोमविश्वेभिरंशुभिः भवानः शुश्रवस्तमः सखा वृधे सन्ते पयांसि समुयन्तु वाजाः संवृष्ण्यान्यभिमातिषाः आप्यायमानो अमृताय सोमदिविश्रवांस्युत्तमानि धिष्वा या ते धामानि हविषा यजन्ति ताते विश्वा परिभोरस्तु यज्ञम् गयस्फानः प्रतरणः सुवीरो वीरः प्रचरा सोमदुर्यान् सोमो धेनुम् सोमो अर्वन्तमाशुम् सोमो वीरम् कर्मण्यम् ददाति सादन्यम् विदर्थ्यम् सभेयम् वितृश्रवणम् यो ददाश तस्मै अशाह्नम् युत्सुपृतनासु पप्रिम् स्पर्शामप्साम् वृजनस्य गोपाम् हरेषु जाम् सुक्षितिम् सुश्रवसञ्जयन्तम् त्वामनुमदेम सोम त्वमिमा ओषधीः सोम विश्वास्त्वमपो अजनयस्त्वङ्गाः त्वमाततन्थोर्वा अन्तरिक्षम् त्वम् ज्योतिषावितमो ववर्थ देवेन नो मनसा देव सोमरायो भागम् सहसावन्नभियुध्य मा त्वातनदीशिषे वीर्यस्योभयेभ्यः प्रचिकित्सागविष्टौ एता उद्या उषसः केतुमक्रतपूर्वे अर्धे रजसो भानुमञ्जते निष्कृण्वाना आयुधानेव धृष्णवः प्रतिगावो ऋषीर्यन्ति मातराः उदवप्तन्नरुणा भानवो वृथा स्वायुजो अरुषीर्गा अयुक्षत अक्रन्नुषासो वयुनानि पूर्वथारुषन्तम् भानुमरुषीरशिश्रयुः अर्चन्ति नारीरपसो न विष्टिभिः समानेन योजनेनापरावताः इषम् वहन्ति सुकृते सुदानवे विश्वेदः यजमानाय सुन्वते अधिपेषाम् शिवपते नृतोरिवापोर्णुते वक्ष उस्रेव वर्जहम् ज्योतिर्विश्वस्मै भुवनाय कृण्वति गावो न व्रजम् यू उषा आवर्तमाः प्रत्यर्चीर्षदस्या अदर्शि वितिष्ठते पाथते कृष्णबभ्वम् स्वरुन्नपेशो विदथेष्वञ्जम् चित्रम् दिवो दुहिता भानुमश्रेत् अतारिष्मतमसस्पारमस्योषा उच्छन्ती वयुना कृणोति श्रिये छन्दो न स्मयते विभाति सुप्रतीकासौ मनसायाजीगः
भास्वती नेत्री सूनृतानाम् दिवस्तवे दुहिता गोतमेभिः प्रजापतो नृवतो अश्वबुद्ध्यानुषो गो अग्राङ्गुपमासि वाजान् उषस्तमस्याम् यशसम् सुवीरम् दासप्रवर्गम् रजिमश्वबुद्ध्यम् सुदंससाश्रवसाया विभासि वाजप्रसूता सुभगे बृहन्तम् विश्वानि देवी भुवनाभिचक्ष्या प्रतीची चक्षुरुर्विया विभाति विश्वम् जीवम् चरसे बोधयन्ति विश्वस्य वाचमविदन्मनायोः पुनः पुनर्जायमाना पुराणी समानम् वर्णमभिशुम्भमाना स्वग्नेव कृत्नुर्विज आमिनानामर्तस्य देवी जरयन्त्यायुः योन्वते दिवो अन्ताङ्गबोध्यपस्वसारम् सनुतर्युयोति प्रमिनते मनुष्या युगानि योषा जारस्य चक्षसा विभाति पशून्न चित्रा सुभगा प्रधाना सिन्धुर्नक्षोद उर्वियाव्यश्वैत् अमिनतीदैव्या निव्रतानि सूर्यस्य चेतिरश्मिभिर्दृशाना उषस्तच्चित्रमाभरास्मभ्यम् वाजिनीवति येन तोकम् च तनयम् च धामहे उषो अद्येह गोमत्यश्वावति विभावरि रेवदस्मे व्युच्छसूनृतावति युक्ष्वा हि वाजिनीवत्यश्वावत्यारुणाम् उषः अथा नो विश्वासौ भगान्यावः अश्विनावर्तिरस्मदा गोमद्दस्राहिरण्यवत् अर्वाग्रथम् समनसा नियच्छतम् या वित्था श्लोकमादिवो ज्योतिर्जनाय चक्रतुः आन ऊर्जम् वहतमश्विना युवम् एह देवामयो भुवा दस्राहिरण्यवर्तनी उषर्बुधो वहन्तु सोमपीतये अग्निः सोमाभिमम् सुमे शृणुतम् वृषणाहवम् प्रतिसूक्तानि हर्यतम् भवतम् दाशुषेमयाः अग्निः सोमायो अद्य वामिदम् वचः सपर्यति तस्मै धत्तम् सुवीर्यम् गवाम् पोषम् स्वश्यम् अग्निः सोमाय आहुतिम् यो वान्दाशार्धविष्कृतिम् स प्रजया सुवीर्यम् विश्वमायुर्व्यश्नवत् अग्निः सोमा चेति तद्वीर्यम् वायदमुष्णीतमवसम् पडिङ्गाः अवाजिरतम् वृषयस्य शेषो विन्दतम् ज्योतिरेकम् बहुभ्याः युवमेतानि दिविरोचनान्यग्निश्च सोमसक्रतोऽधत्तम् युवम् सिन्धोऽङ्ग्रभिषस्तेरवद्यारग्निः सोमावमुञ्चतम् ग्रभीतान् आन्यन्ति वो मातरिष्वाजभारामथ्नादन्यम् परिष्येनो अद्रेः अग्निः सोमा ब्रह्मणा वा वृधानोरुयज्ञाय चक्रथुरुलोकम् अग्निः सोमा हविषः प्रस्थितस्य वीतम् हर्यतम् वृषणाजुषेथा सुशर्माणा स्ववसा हि भूतमथा धत्तम् यजमानाय संयोः यो अग्निः सोमा हविषा सपर्याद्दे भद्री च मनसा यो घृतेन तस्यौ व्रतम् रक्षतम् पातमम्भसो विषेजनाय महि शर्म यच्छतम् अग्निः सोमा सवेदसा सहूतीवनतम् गिराः सन्देवत्रा बभूवथुः अग्निः सोमा वनेन वायो वाङ्घृतेन दाशति तस्मै दीदयतम् बृहत् अग्निः सोमा विमानिनो युवम् हव्याजुजोषतम् आयातमुपनः स च अग्निः सोमापि प्रतमर्वतो न आप्यायन्तामुश्रियाः हव्यसूदाः अस्मे बलानि मघवत्सु धत्तम् कृणुतन्नो अध्वरम् सृष्टिमन्तम् इमम् स्तोममर्हते जातवेदसे रथमिव संवहे मामनीषया भद्राहिनः प्रमदिरस्य संसद्यग्नेः सख्ये मारिषामा वयन्तव यस्मै त्वमायजसे ससाधन्त्यनर्वाक्षेति दधते सुवीर्यम्
स तूतावनैनमश्नोत्यम् हतिरग्ने सख्ये मारिषामा वयन्तव शके मत्वा समिधम् साधयाधि यस्ते देवा हविरदन्त्याहुतम् त्वमादित्याम् आवहताम् ह्यो उष्मस्यग्ने सख्ये मारिषामा वयन्तव भरा मेध्वम् कृणवामा हवींशिते चितयन्तः पर्वणा वयम् जीवातवे प्रतरम् साधयाधियोऽग्ने सख्ये मारिषामा वयन्तव दिशाङ्गोपा अस्य चरन्ति जन्तवोद्विपच्चयदुत चतुष्पदत्तुभिः चित्रः प्रकेत उषसो महाम् अस्यग्ने सख्ये मारिषामा वयन्तव त्वमध्वर्युरुतहोतासि पूर्व्यः प्रशास्ता पोताः जनुषा पुरोहितः विश्वा विद्वाम् आर्त्विज्याधीरपुष्यस्यग्ने सख्ये मारिषामा वयन्तव यो विश्वतः सुप्रतीकः सदृङ्गसि दूरे चित्सन्तळिदिवातिरोचसे रात्र्याश्चिरन्धो अतिदेव पश्यस्यग्ने सख्ये मारिषामा वयन्तव पूर्वो देवा भवतु सुन्वतो रथोऽस्माकम् शंसो अभ्यस्तु दूढ्याः तदा जानीतोत पुष्यतावचोऽग्ने सख्ये मारिषामा वयन्तव वधैर्दुःशंसाम् अपगूढ्यो जहि दूरे वाये अन्तिवाके चिदत्रिणाः अथा यज्ञाय गृणते सुगम् कृध्यग्ने सख्ये मारिषामा वयन्तव यदयुक्था रुषारोहिता रथे वातजूता वृषभस्येव तेरवाः आदिन्वसि वनिनो धूमकेतुनाग्ने सख्ये मारिषामा वयन्तव अधस्वनादुतबिभ्युः पतत्रिणो द्रत्सायत्ते यमसादो व्यस्थिरन् सुगन्तत्ते तावकेभ्यो रथेभ्योऽग्ने सख्ये मारिषामा वयन्तव अयम् मित्रस्य वरुणस्य धायसेवयाताम् मरुताम् हेळो अद्भुतः मृळासु नो भूत्वेषाम् मनः पुनरग्ने सख्ये मारिषामा वयन्तव देवो देवानामसि मित्रो अद्भुतो वसुर्वसो नामसि चारुरध्वरे शर्मन् स्याम तव सप्रथस्तमेऽग्ने सख्ये मारिषामा वयन्तव तत्ते भद्रम् यत्समिद्धस्वेदमे सोमाहुतो जरसे मृळयत्तमः दधासि रत्नम् द्रविणम् च दाशुषेऽग्ने सख्ये मारिषामा वयन्तव यस्मै त्वम् सुद्रविणो ददाशो नागास्तमदिते सर्वदाता यम् भद्रेण शवसा चोदयासि प्रजापताराधसाते स्याम सत्त्वमग्ने सौभगत्वस्य विद्वानस्माकमायुः प्रतिरेहदेव तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः इति प्रथमाष्टके षष्ठोऽध्यायः।